श्री सत्यनारायण व्रत कथा। श्री गणेशाय नमः। श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। श्री व्यास उवाच। एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु। ऋषय ऊचुः। व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। सूत उवाच। नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरर्षये यथैवाह तच्छृणुध्वं समाहिताः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः। ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः केनोपायेन चैतेषां दुःखनाशो भवेद्ध्रुवम् इति सञ्चिन्त्य मनसा विष्णुलोकं गतस्तदा। तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदापद्मवनमालाविभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे। नारद उवाच। नमो वाङ्गमनसातीतरूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रं ततो विष्णुर्नारदं प्रत्यभासत। श्रीभगवानुवाच। किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारद उवाच। मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्नाः पच्यन्ते पापकर्मभिः। तत्कथितं समयेन्नाथ लघुपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि मे मयि। श्रीभगवानुवाच। साधुपृष्टं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मर्ते च दुर्लभं तव स्नेहान्मया वत्स प्रकाशः क्रियतेऽधुना। सत्यनारायणस्यैव व्रतं सम्यग्विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं नारदो मुनिरब्रवीत्। नारद उवाच। किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं विस्तराद्ब्रूहि कदा कार्यं व्रतं प्रभो। श्रीभगवानुवाच। दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धासमन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे ब्राह्मणैर्बान्धवैश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्ष्यमुत्तमं रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा वा गुडस्तथा सपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत्। विप्राय दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रांश्च प्रतिभोजयेत्। प्रसादं भक्षयेद्भक्त्या नृत्यगीतादिकं चरेत् ततश्च स्वगृहं गच्छेत् सत्यनारायणं स्मरन्। एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेद्ध्रुवं विशेषतः कलियुगे लघुपायोऽस्ति भूतले। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। सूत उवाच। अथान्यत् सम्प्रवक्ष्यामि कृतं येन पुरा द्विजाः कश्चित् काशीपुरे रम्ये ह्यासीद्विप्रोऽतिनिर्धनः क्षुत्रिभ्यां व्याकुलो भूत्वा नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणस्वरूपस्तं पप्रच्छ द्विजमादरात् किमर्थं भ्रमसे विप्रमहीं नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां द्विजसन्तमा। ब्राह्मण उवाच। ब्राह्मणो अतिदरिद्रोऽहं भिक्षार्थं वै भ्रमे महीं। उपायं यदि जानासि कृपया कथय प्रभो। वृद्धब्राह्मण उवाच। सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः। तस्य त्वं पूजनं विप्र कुरुष्व व्रतमुत्तमम्। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यामि विप्राया भास्य यत्नतः। सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत। तद्व्रतं संकरिष्यामि यदुक्तं ब्राह्मणेन वै। इति संचिन्त्य विप्रोऽसौ रात्रौ निद्रा न लब्धवान्। ततः प्रातः समुत्थाय सत्यनारायणव्रतं करिष्य इति संकल्प्य भिक्षार्थमगमद्विजः। तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान्। तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत्। सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव साधुजश्रेष्ठो व्रतस्यास्य प्रभावतः। ततः प्रभृति कालं च मासि मासि व्रतं कृतम्। एवं नारायणस्येदं व्रतं कृत्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्तवान्। व्रतमस्य यदा विप्र पृथिव्यां संकरिष्यति तदैव सर्वदुःखं तु मनुजस्य विनश्यति। एवं नारायणो नोक्तं नारदाय महात्मने। मया तत्कथितं विप्राः किमन्यत् कथयामि वः। ऋषय ऊचुः। तस्माद्विप्राच्छ्रुतं केन पृथिव्यां चरितं मुने। तत्सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रजायते। सूत उवाच। शृणुध्वं मुनयः सर्वे व्रतं येन कृतं भुवि। एकदा स द्विजवरो यथा विभव विस्तरैः। बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः। एतस्मिन्नन्तरे काले काष्ठक्रेता समागमत्। बहिः काष्ठं च संस्थाप्य विप्रस्य गृहमाययौ। तृष्णाया पीडितात्मा च दृष्ट्वा विप्रं कृतं व्रतं प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया। कृते किं फलमाप्नोति विस्तराद्वद मे प्रभो। विप्र उवाच। सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं। तस्य प्रसादान्मे सर्वं धनधान्यादिकं महत्। तस्मादेतद्व्रतं ज्ञात्वा काष्ठक्रेतातिहर्षितः। पपौ जलं प्रसादं च भुक्त्वा स नगरं ययौ। सत्यनारायणं देवं मनसा इत्यचिन्तयत्। काष्ठं विक्रयतो ग्रामे प्राप्यते चाद्ययद्धनं। तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति संचिन्त्य मनसा काष्ठं हृत्वा तु मस्तके जगामनगरे रम्ये धनिनां यत्र संस्थितः। तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवानसौ। ततः प्रसन्नहृदयः सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकं कृत्वैकत्र सपादं च गृहीत्वा स्वगृहं ययौ। ततो बन्धून् समाहूय चकार विधिना वृतं। तद्व्रतस्य प्रभावेण धनपुत्रान्वितोऽभवत्। इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। सूत उवाच। पुनरग्रे प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाः। पुरा चोल्कामुखो नाम नृपश्चासीन्महामतिः। जितेन्द्रियः सत्यवादी ययौ देवालयं प्रति। दिने दिने धनं दत्त्वा द्विजान् सन्तोषयत्सुधी। भार्या तस्य प्रमुग्धा च सरोजवदना सती। भद्रशीला नदीतीरे सत्यस्य व्रतमाचरत्। एतस्मिन्नन्तरे तत्र साधुरेकः समागतः। वाणिज्यार्थं बहुधनैरनेकैः परिपूरितः। नावं संस्थाप्य तत्तीरे जगाम नृपतिं प्रति। दृष्ट्वा सा व्रतिनं भूप प्रपच्छ विनयान्वितः। साधुरुवाच। किमिदं कुरुसे राजन् भक्तियुक्तेन चेतसा। प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतं। राजोवाच। पूजनं क्रियते साधो विष्णुरतुलतेजसः। व्रतं च स्वजनैः सार्धं पुत्राद्यावाप्तिकाम्यया। भूपस्य वचनं श्रुत्वा साधुः प्रोवाच सादरं। सर्वं कथय मे राजन् करिष्येऽहं तवोदितं। ममापि सन्ततिर्नास्ति हे तस्माज्जायते ध्रुवम्। ततो निवृत्य वाणिज्यात् सानन्दो गृहमागतः। भार्यायै कथितं सर्वं व्रतं सन्ततिदायकम्। तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् इति लीलावतीं प्राह पत्नीं साधुः ससत्तमः। एकस्मिन् दिवसे तस्य भार्या लीलावती सती भर्तयुक्तानन्दचित्ता भवद्धर्मपरायणा। गर्भिणी सा भवत्तस्य भार्या सत्यप्रसादतः। दशमे मासि वै तस्याः कन्या रत्नमजायत। दिने दिने सा बवृधे शुक्लपक्षे यथा शशि। नाम्ना कलावती चेति तन्नामकरणं कृतं। ततो लीलावती प्राह स्वामिनं मधुरं वचः। न करोसि किमर्थं वै पुरा सङ्कल्पितं व्रतं। साधुरुवाच विवाहसमये त्वस्याः करिष्यामि व्रतं प्रिये इति भार्यां समाश्वास्य जगां नगरं प्रति। ततः कलावती कन्या बवृधे पितृवेश्मनि। दृष्ट्वा कन्यां ततः साधुर्नगरे सखिभिः सह मन्त्रयित्वा द्रुतं दूतं प्रेषयामास धर्मवित्। विवाहार्थं च कन्याया वरं श्रेष्ठं विचारय। तेनाज्ञप्तश्च दूतोऽसौ काञ्चनं नगरं ययौ। तस्मादेकं वणिक्पुत्रं समादाय गतो हि सः। दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्टेन चेतसा। दत्तावान् साधुपुत्राय कन्यां विधिविधानतः। ततो भाग्यवशात्तेन विस्मृतं व्रतमुत्तमम्। विवाहसमये तस्यास्तेन रुष्टो भवत्प्रभुः। ततः कालेन नियतो निजकर्मविशारदः। वाणिज्यार्थं ततः शीघ्रं जामातृसहितो वणिक् रत्नसारपुरे रम्ये गत्वा सिन्धुसमीपतः। वाणिज्यमकरोत् साधुर्जामात्रा श्रीमता सह। तौ गतौ नगरे रम्ये चन्द्रकेतोर्नृपस्य च। एतस्मिन्नेव काले तु सत्यनारायणः प्रभुः भ्रष्टप्रतिज्ञामालोक्य शापं तस्मै प्रदत्तवान्। दारुणं कठिनं चास्य महद्दुःखं भविष्यति। एकस्मिन् दिवसे राज्ञो धनमादाय तस्करः। तत्रैव चागतश्चौरो वणिजौ यत्र संस्थितौ। तपश्चाद्धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव स तु शीघ्रमलक्षितः। ततो दूताः समायाता यत्रास्ते सज्जनो वणिक्। दृष्ट्वा नृपधनं तत्र बद्धानीतौ वणिक्सुतौ। हर्षेण धावमानाश्च प्रोचुर्नृपसमीपतः। तस्करौ द्वौ समानीतौ विलोक्याज्ञापय प्रभो। राज्ञा ज्ञाप्तास्ततः शीघ्रं दृढं बद्धा तु ता विभौ। स्थापितौ द्वौ महादुर्गे कारागारे विचारतः। मायया सत्यदेवस्य न श्रुतं कैस्तयोर्वचः। अतस्तयोर्धनं राज्ञा गृहीतं चन्द्रकेतुना। तच्छापाच्च तयोर्गेहे भार्या चैवातिदुःखिताः। चौरेणापहृतं सर्वं गृहे यच्च स्थितं धनम्। आधिव्याधिसमायुक्ता क्षुत्पिपासातिदुःखिताः। अन्नचिन्तापरा भूत्वा बभ्राम च गृहे गृहे। कलावती तु कन्यापि बभ्राम प्रतिवासरम्। एकस्मिन् दिवसे याता क्षुधार्ता द्विजमन्दिरं गत्वा पश्यद्व्रतं तत्र सत्यनारायणस्य च। उपविश्य कथां श्रुत्वा वरं प्रार्थितवत्यपि। प्रसादभक्षणं कृत्वा ययौ रात्रौ गृहं प्रति। माता कलावतीं कन्यां कथयामास प्रेमतः। पुत्री रातौ स्थिता कुत्र किं ते मनसि वर्तते। कन्या कलावती प्राह मातरं प्रति सत्वरं। द्विजालये व्रतं मातर्दृष्टं वाञ्छितसिद्धिदं। तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यता। सा मुदा तु वणिग्भार्या सत्यनारायणस्य च। व्रतं चक्रे सैव साध्वी बन्धुभिः स्वजनैः सह। भर्तिजामातरौ क्षिप्रमागच्छेतां स्वमाश्रमम्। अपराधं च मे भर्तुर्जामातुः क्षन्तुर्मर्हसि। व्रतेनानेन तुष्टोऽसौ सत्यनारायणः पुनः। दर्शयामास स्वप्नं हि चन्द्रकेतुं नृपोत्तमम्। वन्दिनौ मोचय प्रातर्वणिजौ नृपसत्तम। देयं धनं च तत्सर्वं गृहीतं यत्त्वयाधुना। नो चेत् त्वां नाशयिष्यामि सराज्यधनपुत्रकम्। एवमाभास्य राजानं ध्यानगम्यो भवत्प्रभुः। ततः प्रभातसमये राजा च स्वजनैः सह उपविश्य सभामध्ये प्राह स्वप्नं जनं प्रति। बद्धौ महाजनौ शीघ्रं मोचय द्वौ वणिक्सुतौ। इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनौ समानीय नृपस्याग्रे प्राहुस्ते विनयान्विताः। आनीतौ द्वौ वणिक्पुत्रौ मुक्तौ निगडबन्धनात्। ततो महाजनौ नत्वा चन्द्रकेतुं नृपोत्तमं स्मरन्तौ पूर्ववृत्तान्तं नो चतुर्भयविह्वलौ। राजा वणिक्सुतौ वीक्ष्य वचः प्रोवाच सादरं देवात् प्राप्तं महद्दुःखमिदानीं नास्ति वै भयम्। तदा निगडसन्त्यागं क्षौरकर्माद्यकारयात्। वस्त्रालङ्कारकं दत्त्वा परितोष नृपश्चतौ। पुरस्कृत्य वणिक्पुत्रौ वचसा तोषयेद्भृशम्। पुरानीतं तु यद्द्रव्यं दुग्णीकृत्य दत्तवान्। प्रोवाच ततो राजा गच्छ साधो निजाश्रमम्। राजानं प्रणिपत्याह गन्तव्यं त्वत्प्रसादतः। इत्युक्त्वा तौ महावैश्यौ जग्मतुः स्वगृहं प्रति। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। सूत उवाच। यात्रां तु कृतवान् साधुर्मङ्गलायन पूर्विकां। ब्राह्मणेभ्यो धनं दत्त्वा तदा तु नगरं ययौ। कियद्दूरे गते साधो सत्यनारायणः प्रभुः। जिज्ञासां कृतवान् साधौ किमस्ति तव नौ स्थितम्। ततो महाजनौ मत्तौ हेलया च प्रहस्य वै। कथं प्रक्षसि भो दण्डिन्मुद्रां नेतुं किमिच्छसि। लतापत्रादिकं चैव वर्तते तरणौ मम। निष्ठुरं च वचः श्रुत्वा सत्यं भवतु ते वचः। एवमुक्त्वा गतः शीघ्रं दण्डी तस्य समीपतः। कियद्दूरे ततो गत्वा स्थितः सिन्धुसमीपतः। गते दण्डिनि साधुश्च कृतनित्यक्रियस्तदा। उत्थितां तरणीं दृष्ट्वा विस्मयं परमं ययौ। दृष्ट्वा लतादिकं चैव मूर्छितो न्यपतद्भुवि। लब्धसंज्ञो वणिक्पुत्रस्ततश्चिन्तान्वितोऽभवत्। तदा तु दुहितुः कान्तो वचनं चेदमब्रवीत्। किमर्थं क्रियते शोकः शापो दत्तश्च दण्डिना। शक्यते तेन सर्वं हि कर्तुं चात्र न संशयः। अतस्तच्छरणं यामो वाञ्छतार्थो भविष्यति। जामातुर्वचनं श्रुत्वा तत्सकाशं गतस्तदा। दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरं। क्षमस्व चापराधं मे यदुक्तं तव सन्निधौ। एवं पुनः पुनर्नत्वा महाशोकाकुलोऽभवत्। प्रोवाच वचनं दण्डी विलपन्तं विलोक्य च। मा रोदीह शृणु मद्वाक्यं मम पूजा बहिर्मुखः। ममाज्ञया च दुर्बुद्धे लब्धं दुःखं मुहुर्मुहुः। तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः। साधुरुवाच। त्वन्मायामोहिताः सर्वे ब्रह्माद्यास्त्रिदिवौकसः। न जानन्ति गुणान् रूपं तवाश्चर्यमिदं प्रभो। मूढोऽहं त्वां कथं जाने मोहितस्तव मायया। प्रसीद पूजयिष्यामि यथा विभवविस्तरैः। पुरा वित्तं च तत्सर्वं त्राहि मां शरणागतं। श्रुत्वा भक्तियुतं वाक्यं परितुष्टो जनार्दनः। वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्दधे हरिः। ततो नावं समारुह्य दृष्ट्वा वित्तप्रपूरितां। कृपया सत्यदेवस्य सफलं वाञ्छितं मम। इत्युक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथाविधि। हर्षेण च भवत्पूर्णः सत्यदेवप्रसादतः। नावं संयोज्य यत्नेन स्वदेशगमनं कृतं। साधुर्जामातरं प्राह पश्य रत्नपुरीं मम। दूतं च प्रेषयामास निजवित्तस्य रक्षकं। ततोऽसौ नगरं भूत्वा साधुर्भार्यां विलोक्य च। प्रोवाच वाञ्छितं वाक्यं नत्वा बन्धाञ्जलिस्तदा। निकटे नगरस्यैव जामात्रा सहितो वणिक्। आगतो बन्धुवर्गैश्च वित्तैश्च बहुभिर्युतः। श्रुत्वा दूतमुखाद् वाक्यं महाहर्षवती सती। सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति। व्रजामि शीघ्रमागच्छ साधुर्सन्दर्शनाय च। इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च। प्रसादं च परित्यज्य गता सापि पतिं प्रति। तेन रुष्टाः सत्यदेवो भर्तारं तरणिं तथा। संहृत्य च धनैः सार्धं जले तस्यामवज्जयत्। ततः कलावती कन्या न विलोक्य निजं पतिं शोकेन महता तत्र रुदन्ती चापतद्भुवि। दृष्ट्वा तथाविधां नावं कन्यां च बहुदुःखितां भीतेन मनसा साधु किमाश्चर्यमिदं भवेत्। चिन्त्यमानाश्च ते सर्वे बभूवुस्तरिवाहकाः। ततो लीलावती कन्यां दृष्ट्वा सा विह्वलाभवत्। विललापातिदुःखेन भर्तारं चेदमब्रवीत्। इदानीं नौकया सार्धं कथं सोऽभूदलक्षितः। न जाने कस्य देवस्य हेलया चैव सा हृता। सत्यदेवस्य माहात्म्यं ज्ञातुं वा केन शक्यते। इत्युक्त्वा विललापैव ततश्च स्वजनैः सह। ततो लीलावती कन्यां क्रौडे कृत्वा रुरोदः। ततः कलावती कन्या नष्टे स्वामिनि दुःखिता। गृहीत्वा पादुके तस्यानुगतुं च मनोदधे। कन्ययाश्चरितं दृष्ट्वा सभार्यः सज्जनो वणिक् अतिशोकेन सन्तप्तश्चिन्तयामास धर्मवित्। हृतं वा सत्यदेवेन भ्रान्तोऽहं सत्यमायया। सत्यपूजां करिष्यामि यथा विभव विस्तरैः। इति सर्वान् समाहूय कथयित्वा मनोरथं नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः। ततस्तुष्टः सत्यदेवो दीनानां परिपालकः। जगादवचनं चैनं कृपया भक्तवत्सलः। त्यक्त्वा प्रसादं ते कन्यापतिं द्रष्टुं समागता। अतो दृष्टो भवत्तस्याः कन्यकायाः पतिर्ध्रुवं। गृहं गत्वा प्रसादं च भुक्त्वा सा याति चेत् पुनः। लब्धभर्तृसुता साधो भविष्यति न संशयः। कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसादं च बुभोजसा। पश्चात् सा पुनरागत्य ददर्श स्वजनं पतिं। ततः कलावती कन्या जगाद पितरं प्रति। इदानीं च गृहं याहि विलम्बं कुरुसे कथम्। तच्छ्रुत्वा कन्यका वाक्यं सन्तुष्टो भूद्वणिक्सुतः। पूजनं सत्यदेवस्य कृत्वा विधिविधानतः। धनैर्बन्धुगणैः सार्धं जगाम निजमन्दिरं। पौर्णमास्यां च सङ्क्रान्तौ कृतवान् सत्यस्य पूजनम्। इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः। सूत उवाच। अथान्यच्च प्रवक्ष्यामि शृणुध्वं मुनिसत्तमाः। आसीत् तुङ्गध्वजो राजा प्रजापालनतत्परः। प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापसः। एकदा स वनं गत्वा हत्वा बहुविधान् पशून्। आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनं। गोपाः कुर्वन्ति सन्तुष्टा भक्तियुक्ताः सबान्धवाः। राजा दृष्ट्वा तु दर्पेण न गतो न ननामसः। ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भुक्त्वा सर्वे यथेप्सितं। ततः प्रसादं सन्त्यज्य राजा दुःखमवापसः। तस्य पुत्रशतं नष्टं धनधान्यादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम्। अतस्तत्रैव गच्छामि यत्र देवस्य पूजनं। मनसा तु विनिश्चित्य ययौ गोपालसन्निधौ। ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृपः। सत्यदेवप्रसादेन धनपुत्रान्वितोऽभवत्। इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ। य इदं कुरुते सत्यव्रतं परमदुर्लभं। शृणोति च कथां पुण्यां भक्तियुक्तः फलप्रदां। धनधान्यादिकं तस्य भवेत् सत्यप्रसादतः। दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात्। भीतो भयात् प्रमुच्येत सत्यमेव न संशयः। ईप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत्। इति वः कथितं विप्राह सत्यनारायणव्रतं। यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विशेषतः कलियुगे सत्यपूजा फलप्रदा। केचित् कालं वदिष्यन्ति सत्यमीशं तमेव च। सत्यनारायणं केचित् सत्यदेवं तथा परे। नानारूपधरो भूत्वा सर्वेषामीप्सितप्रदम्। भविष्यति कलौ सत्यव्रतरूपी सनातनः। श्रीविष्णुना धृतं रूपं सर्वेषामीप्सितप्रदं। य इदं पठते नित्यं शृणोति मुनिसत्तमाः। तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः। व्रतं यैस्तु कृतं पूर्वं सत्यनारायणस्य च। तेषां त्वपरजन्मानि कथयामि मुनीश्वराः। शतानन्दो महाप्राज्ञः सुदामा ब्राह्मणो ह्यभूत्। तस्मिन् जन्मनि श्रीकृष्णं ध्यात्वा मोक्षमवापः। काष्ठभारवहो भिल्लो गुहराजो बभूवः। तस्मिन् जन्मनि श्रीरामं सेव्यं मोक्षं जगाम वै। उल्कामुखो महाराजो नृपो दशरथोऽभवत्। श्रीरङ्गनाथं सम्पूज्य श्रीवैकुण्ठं तदागमत्। धार्मिकः सत्यसन्धश्च साधुर्मोरध्वजोऽभवत्। देहार्धं क्रकचैश्चित्वा दत्त्वा मोक्षमवापः। तुङ्गध्वजो महाराजः स्वायम्भुवोऽभवत् किल। सर्वान् भागवतान् कृत्वा श्रीवैकुण्ठं तदागमत्। भूत्वा गोपाश्च ते सर्वे व्रजमण्डलवासिनः। निहत्य राक्षसान् सर्वान् गोलोकं तु तदा ययुः। श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायण व्रतकथायां पंचमोऽध्यायः। प्रिय दर्शकों, इस कथा को पूर्णमासी के दिन श्रवण करने से आपके घर में सुख शांति, व्यापार की वृद्धि, रोजगार की प्राप्ति एवं सकल कामनाएं सिद्ध होती हैं। आप पूर्णमासी के दिन भगवान सत्यनारायण की यह 5 अध्याय की कथा अवश्य श्रवण करें। और हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राम।